यानस्य आगमनानन्तरं ते पुरातन इंजिनियर अतः कोल क्लीनिंग कुर्वन्ति पश्यतु कोल क्लीनिंग कुर्वन्ति सः इदानीं कोल क्लीनिंग करोति एव पुरातन इंजिन सर्वं वाल सर्वं पश्यतु अत्रैव कोल स्थापयन्ति इंजिन पश्यतु पुरातन इंजिन पुरातन यानात् कियत् गुम्रः आगच्छति इति पश्यतु अत्र स्टीम् इञ्जिन् तः जलं बाष्पं च आगच्छति पुरातनयानमेव किन्तु दार्जिलिङ्ग् हिमालय रेल्वे लैन् इति सर्वकारीयसंस्था बहु सम्यक् रीत्या एतस्य यानस्य संरक्षणं कुर्वन्ति इति महनीय विषयमेव तस्य स्थानस्य नाम बटासिया लूप इति स्थाने अस्माकं स्टीम् इञ्जिन् यानं किञ्चित् समयं तिष्ठति अत्र ते जलं पूर्णं कुर्वन्ति अनन्तरं रीफिल्लिङ्ग् आफ् कोल् एतत् सर्वं ते कुर्वन्ति एतत्तु शतवर्ष पुरातन इञ्जिन् एव 100+ years old इञ्जिन् बट् स्टिल् मेण्टेन् अण्ड् इन् गुड् कण्डीशन् जनाः तस्य पुरतः स्थित्वा ते छायाचित्रं स्वीकुर्वन्ति